सर्वलोकैकनाथेश्वरं शाश्वतं शिवमच्युतं नारायणं महादेवं विश्वात्मानं परायणं नारायणं परोज्योते आत्मा नारायण पर नारायण परो ब्रह्म तत्त्वं नारायण पर नारायण परो ध्याता ज्ञानं नारायण परः यच्च किञ्चित् जगत् सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्यन्नारायणस्थितः अनन्तमव्ययं कविं समुद्रेऽन्तं विश्वसम्भवम् प्रत्येकाशं हृदयं चाप्यधोमुखम् अधोनिश्चावितस्यान्ते नाभ्यामुपरि तिष्ठति ज्वालमालाकुलं भाति विश्वस्य यतनं महत् सन्ततं शिलाभिस्तु लम्बत्य कोशसन्निभं तस्यान्ते सुषिरं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महानग्निर्विश्वार्चिर्विश्वतोमुखः सौरभूर्वे भजन्तिष्ठन्नाहारामजरः कविः वीर्यगोर्ध्वामधशायैरश्मयस्तस्य सन्तत सन्तापयति स्वन्देहमापादत्तदमस्तकः तस्य मध्ये वहिंशिखा अनियोर्ध्या व्यवस्थितः नीलतो यदमध्यस्थः विद्युल्लेखेव भास्वरा नैवारशोकवतन्वे पीताभास्वर्त्यणुपमा तस्या शिखायाः मध्ये परमात्मा व्यवस्थितः सः ब्रह्मस्य शिवस्य हरे सेन्द्रस्तोऽक्षरपरमस्वराट् ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 आयुर्बलं यशोवर्च प्रजापशो यशोनि च ब्रह्मप्रज्ञान् च मेधान् च तन्नो देहि तन्नो देहि બરાબર શું કહેવાય?